श्री गुरुभ्यो नमः हरिः ओम। अस्य श्री रुद्राध्याय प्रश्न महामंत्रस्य अघोर ऋषिः अनुष्ठुप छन्दः संकर्षण मूर्ति स्वरूपो योऽसावादित्यः परमपुरुषस्य एष रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः। छञ्च मे मजश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संवित् च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लघश्च मरुतं च मे मृतं च मे जक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्पं च मे न मित्रं च मे भयं च मे सुगं च मे शगनं च मे सूषा च मे सुदिनं च मे। ॐ शान्ति शान्ति शान्तिः। ॐ वन्देऽहं मङ्गलात्मानं भास्वन्तं वेदविग्रहम् याज्ञवल्क्यं मुनिश्रेष्ठं जिष्णुं हरिहरप्रभम् जितेन्द्रियं जितक्रोधं सदा ध्यानपरायणम् आनन्दनिलयं वन्दे योगानन्दमुनीश्वरम् प्रणम्याद्यं दिनमणिं योगीश्वरशिरोमणिम् सर्वज्ञं याज्ञवल्क्यं तक्षिष्यं कात्यायनं मुनिम्। गणपादिज्ञेहवामहे प्रियानाहं त्वा प्रियपादिज्ञेहवामहे निधीनां त्वा निधिपतिज्ञेहवामहे वसो मम। ॐ श्रीमहागणपतये नमः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो तयिषभे नमः बाहुभ्यामुतते नमः याते रुद्रशिवा तनोरघोरापापकाशिनी तया आनस्तन्वा सन्ता मया गिरीशन्ताभिचाकशीः यामिषम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गेरित्रताङ्को रुमाहिज्ञसी पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्चावदामसि यथा आनः सर्वविज्जगदयक्ष्मग्सुमन असत् अध्यावोचदधि भक्ता प्रथमो नैयव्योऽभिषक् अहीयज्ञश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यो धराचीय प्रासुवा असंयस्ताम्रो आरुण उत बभ्रः सोमङ्गलाः ये चैनग्ने रुद्राभितो दिक्षुश्रिताः सहस्रसो वैषाग्ने हेलायीमहे असंयो वसत्पातिनीलग्रीभो विलोहितः
उतैनम् गोपादृश्रन् दृश्रन्नुदहार्यस्य दृष्ट्वा मृळयातिनः नमो अस्तु नीरग्रीवाय सहस्राक्षाय भीलुषे अथो ये अस्य सत्त्वा नो हन्तेभ्यो करन्नमाः प्रपञ्च धन्वानस्त्वमुभयोराज्ञोर्ज्याम् याश्च ते हस्तयिषभपरात भागवोपप विर्ज्यन्धनुःकपर्दिनो विशल्यो बाणावाम् उत अने सन्नस्य या इषावाभुरस्य निषङ्गधिः परीते धन्वानो हेतिरस्मान् वृणक्तु विश्वताः अथो ययीषु धिस्तभारे अस्मन्निधे एहितम् याते एहेतम् मे रुष्टमहस्ते ए बभूवते धनोः तयास्मान् विश्वतस्तमायक्ष्मया परीभुजा अवदत्यधनुष्ट्वग्सहस्राक्षसते एषुधे निशीर्यशल्यानाम् मुखा आशिवो नः सुमना भव नमस्त आयुधायाना आतताय भिष्णवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वाने मानो महान्तमुतमानो अर्भकम् मानमुक्षम् तमुतमानमुक्षितम् मानो अवधीयपितरम् मोतमातरम् मानप्रियास्तन्वो रुद्ररीरिषः मानस्तोकेतना ये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः मानो अवीरान् रुद्रभामिनो अवधीर्हविष्मम् तस्सधमित्वा आहवामहे नमो हिरण्यबाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्य पशूनाम् पतये नमः नमः षट्पिञ्जराय त्विषीमते पथीनाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमः नमो बभ्रुषाया व्याधिनेन्नानाम् पतये नमो नमो भवस्य हेत्ति जगताम् पतये नमः नमो रुद्राय आततायिने क्षेत्राणाम् पतये नमो नमः सूतायाहम् जीवनानाम् पतये नमः नमो रोहीतायस्तपताये वृक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृताय उषाधीनाम् पतये नमः नमो मन्त्रिणे वाणिजाय कक्षाणाम् पताये नमो नम उच्चैर्घोषाया क्रन्दयते पत्तीनाम् पताये नमः नमः कृत्स्नायताय धावाते सत्त्वानाम् पताये नमो नमः सहमानाय निव्याधिना व्याधिनीनाम् पताये नमः नमः ककुभाय निषङ्गिणे अस्तेनानाम् पताये नमो नमो निचेरवे परिचरायारण्यानाम् पताये नमः नमो वञ्चते परिवञ्चतेऽस्तायूनाम् पताये नमो नमो निषङ्गिनायुषु धिमतेऽस्कराणाम् पताये नमः
नमस्सृगायिभ्यो जिगा अग्नेद्भ्यो मुष्णताम् पदये नमो नमो शिवद्भ्यो नक्तञ्चरभ्यो विकृन्तानाम् पदये नमः नम उष्णीषिणे गिरिचराय कुलुञ्चानाम् पतये नमो नम युषमद्भ्यो अघन्वायिभ्यश्च भो नमः नम आतन्भानेभ्यप्रतिददानेभ्यश्च भो नमो नम आयच्छद्भ्योऽस्यद्भ्यश्च भो नमः नमो अविसृजद्भ्यो विद्यद्भ्यश्च भो नमो नमः स्वपद्भ्यो जाग्रभ्यश्च भो नमः नमः शयानेभ्य आशीनेभ्यश्च भो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च भो नमः नमः सभाभ्यः सभापातिभ्यश्च भो नमो नमोऽश्वेभ्योऽश्वपतिभ्यश्च भो नमः नमाम् व्याधिनेभ्यो विविध्यम् तेभ्यश्च भो नमो नम उगणाभ्यस्तृग्भ्यश्च भो नमः नमो गणेभ्यो गणपातिभ्यश्च भो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च भो नमः नमो वृत्सेभ्यो वृत्सपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमः नमः सेनाभ्यः सेनानिभ्यश्च भो नमो नमो अरथिभ्यो अरथेभ्यश्च भो नमः नमः क्षत्रभ्यः सङ्ग्रहीतृभ्यश्च भो नमो नमो महद्भ्यो अर्भकेभ्यश्च भो नमः नमस्तक्षभ्योऽथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमः नमो निषादेभ्यः पुञ्जिष्टेभ्यश्च भो नमो नमः स्वनिभ्यो मृगयुभ्यश्च भो नमः स्वपादिभ्यश्च भो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतागे च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने संयुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिभिष्टाय च नमो मेरुष्टमाय च शूमते च नमो अक्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च सवृधे च नमो ग्रियाय च प्रथमाय च नमः आशवे चाधिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय च वस्तुन्याय च नमो ओनाधेयाय च द्वीप्याय च नमो अज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्याय च कल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुरथाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिने च वरूथिने च
नमः श्रुताय च श्रुतसेनाय च नमो मृन्दुभ्याय च हनन्याय च नमो घृष्णवे च प्रमृषाय च नमो निषङ्गिणे च शुधिमते च नमस्तीक्ष्णेशावे च युधिने च नमस्वायुधाय च सुधन्वाने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नाधेयाय च वैशन्ताय च नमः कूप्याय च भट्याय च नमः ईद्याय च सत्याय च नमो मेघ्याय च विद्युद्याय च नमो वत्याय च वश्याय च नमो वात्याय च रेष्प्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपताये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवताराय च नमः पार्याय च भार्याय च नमः प्रतराणाय चोत्तराणाय च नमस्तीर्थ्याय च पूर्याय च नमः षष्ट्याय च फेन्याय च नमः सिगत्याय च प्रभाह्याय च नमः किग्गेशिलाय च क्षयणाय च नमः कपद्दिने च पुलस्तिने च नमः हिरण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृद्याय च निवेष्ट्याय च नमः काट्याय च गह्वरेष्ठाय च नमः सुष्ट्याय च हरित्याय च नमः पाग्नेयाय च रजस्याय च नमो लोप्याय चोरप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पन्नाय च पन्नसदाय च नमः उद्गुरमाणाय च भिघ्नते च नमः आखिदते च प्रखिदते च नमः इषगद्भ्यो धनुष्कृद्भ्यश्च भो नमः नमो वक्किरिकेभ्यो देवानाग्रहृदायेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः आनिर्हतेभ्यः द्रापे अन्धसस्पते दरिद्रनीलोहिता आसाम् प्रजानामेषाम् सूनाम् मेर्मोरोन्मोचन किञ्चन मामत् इमा रुद्राय तपसे एकपद्दिने अक्षयद्वीराय प्रभारामहे मती यथा समसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननाथुरम् याते रुद्रशिवा तनोः शिवा विश्वाः आभेषजी शिवऋतस्य भेषजीतया आनो न जीवसे
परिणो हेति रुद्रस्य वृज्यात् परित्वेषस्य धर्मतिर्महीगात् अवस्थिरा मघवद्भ्यस्तनुष्वमेध्वस्तोकायतनायाय मृळा मीलुष्टमशिवातमशिवो नः सुमना आभव परमे वृक्ष आयूधन् निधाय कृत्तिम् वसा आन आचारपिना आकम् बिभ्रदागहि विकीरिद्रविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रज्ञे हेतयोऽन्यमस्पन्दिवापन्तु ताः सहस्राडिसहस्रसो भाः क्वोस्तवा हेतयाः तासामीशा आनो भगवपराचीना मुखा आकृधि असङ्ख्याता सहस्राणि ये रुद्रा अधिभूम्याम् तेषा अग्रे सहस्रयो जने वधन्वा आनितन्मसि अस्मिन्वा हत्या अर्णवेऽन्तरिक्षे भवा अधि तेषा अग्रे सहस्रयो जने वधन्वा आनितन्मसि नीलग्रीवाश्चितिकण्ठादिवग्ने रुद्रा उपश्रिताः तेषा अग्नसहस्रयो जने वधन्वा आनितन्मसि नीलग्रीवाश्चितिकण्ठाः सर्वा अधक्षमाचलाः तेषा अग्नसहस्रयो जने वधन्वा आनितन्मसि ये वृक्षेषु षट्पिञ्जरानीनग्रीवा विलोहिताः तेषा अग्नसहस्रयो जने वधन्वा आनितन्मसि ये भूतानामधिपतयो विशिकासकवर्दिनाः तेषा अग्नसहस्रयो जने वधन्वा आनितन्मसि ये पथाम् पातिरक्षिणामैलभृदा आयुर्युधाः तेषा अग्नसहस्रयो जने वधन्वा आनितन्मसि ये तीर्थानि प्रचरन्ति शृकाहस्तानि शङ्गिणाः तेषा अग्नसहस्रयो जने वधन्वा आनितन्मसि येऽन्ये एषु विविध्यन्ति पात्रे एषु पिबातो जनान् तेषा अग्नसहस्रयो जने वधन्वा आनितन्मसि य एतामन्तश्च भूया अग्नसश्च दिशो रुद्रावीतस्थिरे तेषा अग्नसहस्रयो जने वधन्वा आनितन्मसि नमोऽस्तु रुद्रेभ्यो ये दिव्येषाम् वर्षमिषावः तेभ्यो दश प्राचीयर्दश दक्षिणा दश प्रतीचीयर्दशोदीचीयर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु तेऽन्विष्मो यश्च नो द्वेष्टितमे एषाम् जम्भे दद्मः नमो अस्तु रुद्रेभ्यो येऽन्तरिक्षे एषाम् पातयिषामः तेभ्यो दश प्राचीयर्दश दक्षिणा दश प्रतीचीयर्दशोदीचीयर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु तेऽन्विष्मो यश्च नो द्वेष्टितमे एषाम् जम्भे दद्मः नमो अस्तु रुद्रेभ्यो ये पृथिव्याम् येषामन्नमिषावः तेभ्यो दश प्राचीयर्दश दक्षिणा दश प्रतीचीयर्दशोदीचीयर्दशोर्ध्वाः
तेभ्यो नमो अस्तु तेन अमृळयन्तु तेन अवन्तु ते अन्विष्मो यश्च नो अद्वेष्टितमे एषाम् जम्भे एतद्मः ॐ नमो भगवते रुद्राय ॐ शान्तिः शान्तिः शान्तिः